ॐ श्री परमात्मने नमः। अथ श्री विष्णुसहस्रनामस्तोत्रम्। यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे। नमः समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। वैशम्पायन उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभासत। युधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कं कमर्चन्तः प्राप्नुयुर्मानवः शुभम्। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्मसंसारबन्धनात्। भीष्म उवाच जगत्प्रभुं देवदेव मनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः। तमेव चार्चयन्नित्यं भक्त्या पुरुषमव्ययं ध्यायन् स्तुवन् नमस्यश्च यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखातिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैरर्चेन्नरः सदा। परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणम्। पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां योऽव्ययः पिता। यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृत् भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः। अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च। योगो योगविदां नेता प्रधानः पुरुषेश्वरः नारसिंहः वपुः श्रीमान् केशवः पुरुषोत्तमः। सर्वः सर्वः शिवः स्थाणुर्भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः। स्वयंभुः शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः। अप्रमेयो ऋषिकेशः पद्मनाभो मरः प्रभुः। विश्वकर्मा मनुस्त्वष्टा। स्थविष्ठस्थविरो ध्रुवः। अग्राह्यः शाश्वतः कृष्णो लोहिताक्षप्रतर्दनः। प्रभूतस्त्रीककुब्धाम पवित्रं मङ्गलं परम्। ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः। हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः। ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः। अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान्। सुरेशः शरणं शर्मा विश्वरेता प्रजाभवः। अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः। अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः। वृषकपिरमेयात्मा सर्वयोगविनिःसृतः। वसुर्वसुमना सत्यः समात्मा संमितः समः। अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। रुद्रो बहुशिरा बभ्रुर्विश्वयोनिः शुचिस्रवाः। अमृतः शाश्वतस्थाणुर्वरारोहो महातपाः। सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः। वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः। लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः। चतुरात्मा चतुर्व्यूहश्चतुर्दंष्ट्रश्चतुर्भुजः। भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः। अनघो विजयो जेता विश्वयोनिः पुनर्वसुः। उपेन्द्रो वामनः प्रांशुरमोघशुचिरुर्जितः। अतीन्द्रः सङ्ग्रहः सर्गो हृतात्मा नियमो यमः। वेद्यो वेद्यः सदा योगी वीरः माधवो मधुः। अतीन्द्रियो महामायो महोत्साहो महाबलः। महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः। अनिर्देश्य वपुः श्रीमान्नमेयात्मा महादृधृक्। महेश्वासो महीभर्ता श्रीनिवासः सतां गतिः। अनिरुद्धसुरानन्दो गोविन्दो गोविदां पतिः। मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः। हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः। अमृत्यो सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः। अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिहा। गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः। निमिषो निमिषस्रग्वी वाचस्पतिरुदारधीः। अग्रणी ग्रामणी श्रीमान्यायो नेता समीरणः। सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात्। आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः। अहः संवत्सरो वह्निरनिलो धरणीधरः। सुप्रसादः प्रसन्नात्मा विश्वधृक् विश्वभुग्विभुः। सत्कर्ता सत्कृता साधुर्जह्नुर्नारायणो नरः। असङ्ख्येयो प्रमेयात्मा विशिष्टशिष्टकृत्शुचिः। सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदा सिद्धिसाधनः। वृषाहि वृषभो विष्णुर्वृषपर्वा वृषोदरः। वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः। सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः। नैकरूपो बृहद्रूपः शिपिविष्टप्रकाशनः। ओजस्तेजोद्युतिधरः प्रकाशात्मा प्रतापनः। हृद्धा स्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः। अमृतांशुद्भवो भानुः शशबिन्दुसुरेश्वरः। औषधं जगता सेतुः सत्यधर्मपराक्रमः। भूतभव्यभवन्नाथः पवनः पावनो नलः। कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः। युगादिकृद्युगावर्तो नैकमायो महासनः। अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित्। इष्टो विशिष्टशिष्टेष्टः शिखण्डी नहुषो वृषः। क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः। अच्युतः प्रतितः प्राणः प्राणदो वासवानुजः। अपां निधिरधिष्ठानमप्रमत्तः प्रतिष्ठितः। स्कन्दः स्कन्दधरो धूर्यो वरदो वायुवाहनः। वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः। अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः। अनुकूलः सतावर्तः पद्मी पद्मनिभेक्षणः। पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत्। महर्द्धिर्ऋद्धवृद्धात्मा महाक्षो गरुडध्वजः। अतुलः सरभो भीमः समयज्ञो हविर्हरिः। सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः। विक्षरो रोहितो मार्गो हेतुर्दामोदरः सः। महीधरो महाभागो वेगवानमितासनः। उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः। करणं कारणं कर्ता विकर्ता गहनो गुहः। व्यवसायो व्यवस्थानः संस्थानः स्थानदो ध्रुवः। परर्धिः परमस्पष्टस्तुष्टः पुष्टः सुवेक्षणः। रामो विरामो विरजो मार्गो नेयो नयो नयः। वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः। वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः। हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः। ऋतुः सुदर्शनः कालः परमेष्ठिपरिग्रहः। उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः। विस्तारस्थावरस्थाणुः प्रमाणं बीजमव्ययम्। अर्थो नर्थो महाकोशो महाभोगो महाधनः। अनिर्विण्णस्थविष्टो भूर्धर्मयूपो महामखः। नक्षत्रनेमिर्नक्षत्री क्षमा क्षामः शमीहनः। यज्ञ इज्यो महेज्यश्च क्रतुः शत्रं शतां गतिः। सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम्। सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत्। मनोहरो जितक्रोधो वीरबाहुर्विदारणः। स्वापनस्ववसो व्यापी नैकात्मा नैककर्मकृत्। वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः। धर्मगुप्धर्मकृद्धर्मी सदसत्क्षरमक्षरम्। अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः। गभस्तिनेमि सत्त्वस्थ सिंहो भूतमहेश्वरः। आदिदेवो महादेवो देवेशो देवभृद्गुरुः। उत्तरो गोपतिर्गोप्ता ज्ञानगम्यपुरातनः। शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः। सोमपोऽमृतपः सोमः पुरुजित्पुरुषोत्तमः। विनयो जयः सत्यसन्धो दासार्हः सत्त्वतां पतिः। जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः। अम्भो निधिरनन्तात्मा महोदधिशयोऽन्तकः। अजो महार्हः स्वाभाव्यो जितामित्रप्रमोदनः। आनन्दो नन्दनो नन्दः सत्यधर्मत्रिविक्रमः। महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः। त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत्। महावराहो गोविन्दः सुषेणा कनकाङ्गदी। गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः। वेधास्वाङ्गो जितः कृष्णो दृढसङ्कर्षणोच्युतः। वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगहानन्दी वनमालिहलायुधः। आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः। सुधन्वाखण्डपरशुर्दारुणो द्रविणाप्रदः दिविस्पृक् सर्वदृग्व्यासो वाचस्पतिरयो निजः। त्रिसामा सामगः साम निर्वाणं भेषजं भिषक् सन्न्यासकृच्छमा शान्तो निष्ठा शान्तिपरायणं। शुभाङ्गः शान्तिदः स्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः। अनिवर्ती निवृत्तात्मा संक्षिप्ता क्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवासः श्रीपतिः श्रीमताम्बरः। श्रीदः श्रीशः श्रीनिवासः श्रीनिधि श्रीविभावनः। श्रीधरः श्रीकरः श्रेयः श्रीमाल्लोकत्रयाश्रयः। स्वक्षः स्वङ्गः सदानन्दो नन्दिज्योतिर्गणेश्वरः। विजितात्मा विधेयात्मा सत्कीर्तिश्छिन्न संशयः। उदीर्णः सर्वतश्चक्षुरनीशः शाश्वतस्थिरः। भूषणो भूतिर्विशोकः शोकनाशनः। अर्चिष्मानर्चितकुम्भो विशुद्धात्मा विशोधनः। अनिरुद्धो प्रतिरथः प्रद्युम्नो मितविक्रमः। कालनेमिर्निहावीरः शौरीशूरजनेश्वरः। त्रिलोकात्मा त्रिलोकेश केशवः केशिहा हरिः। कामदेवः कामपालः कामी कान्तकृतागमः। अनिर्देश्य वपो विष्णुर्वीरोऽनन्तो धनञ्जयः। ब्रह्मण्यो ब्रह्मकिद् ब्रह्मा ब्रह्म ब्रह्म विवर्धनः। ब्रह्मविद् ब्रह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणः प्रियः। महाक्रमो महाकर्मा महातेजा महोरगः। महाक्रतुर्महायज्वा महायज्ञो महाहविः। स्तव्यस्तव प्रियस्तोत्रं स्तुतिस्तोतारणः प्रियः। पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरनामयः। मनोजवस्तीर्थकरो वसुरेता वसुप्रदः। वसुप्रदो वासुदेवो वसुर्वसुमनाहविः। सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः। सूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः। भूतावासो वासुदेवः सर्वासु निलयो नलः। दर्पः दर्पदो दृप्तो दुर्धरोथा पराजितः। विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान्। अनेकमूर्तिरव्यक्तः शतमूर्तिः शताननः। एको नैकः सवः कः किं यत्तत्पदमनुत्तमम्। लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः। सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी। वीरः विषमः शून्यो घृतासीरचलश्चलः। अमानी मानदो मान्यो लोकस्वामी त्रिलोकदृक्। सुमेधा मेधजो धन्यः सत्यमेधाधराधरः। तेजो वृषो द्युतिधरः तेजो वृषो द्युतिधरः सर्वशस्त्रभृताम्बरः। प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः। चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः। चतुरात्मा चतुर्भावश्चतुर्वेदस्विदेकपात्। समावर्तो निवृत्तात्मा दुर्जयो दुरितक्रमः। दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः। शुभाङ्गो लोकसारङ्गः सुतन्तुस्तन्तुवर्धनः। इन्द्रकर्मा महाकर्मा कृतकर्म कृतागमः। उद्भवः सुन्दरः सुन्दो रत्ननाभा सुलोचनः। अर्को वाजसना शृङ्गी। जयन्तः सर्वविजयी। सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महारथो महागर्तो महाभूतो महानिधिः। कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनोऽनिलः अमृतासोऽमृतवपुः सर्वज्ञ सर्वतोमुखः। सुलभः सुव्रतः सिद्धः शत्रुजिच्छत्रुतापनः न्यग्रोधो दुम्बरोस्वत्थश्चाणूरान्ध्रनिषूदनः। सहस्रार्चिर्सप्तजिह्वा सप्तैधा सप्तवाहनः अमूर्तिरनघोचिन्त्यो भयकृद्भयनाशनः। अणुर्बृहत्कृशस्थूलो गुणभिन् निर्गुणो महान् अधृतः स्वधृतः स्वास्य प्राग्वंशो वंशवर्धनः। भारभृत्कथितो योगी योगी सः सर्वकामदः। आश्रमः श्रमणः क्षामः सुपर्णो वायुवाहनः। धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्वसहो नियन्ता नियमो यमः। सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियार्होर्हः प्रियकृत्प्रीतिवर्धनः। विहाय सद्गतिर्ज्योतिः सुरुचिर्हुतभुग्विभुः रविर्विरोचना सूर्यः सवितारविलोचनः। अनन्तो हुतभुग्भोक्ता सुखदो नैकजोऽग्रजः अनिर्विण्णः सदामर्षि लोकाधिष्ठानमद्भुतः। सनातनतमः कपिलः कपिरव्ययः स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणः। अरौद्रः कुण्डली चक्री विक्रम्युर्जितशासनः सप्तातिगः सप्तसहः शिशिरः सर्वरीकरः। अक्रूरः पेशलो दक्षो दक्षिणः क्षमिणाम्बरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः। उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणासन्तो जीवनः पर्यवस्थितः। अनन्तरूपोऽनन्तश्रीर्जितमन्युर्भयापहः चतुस्रस्रो गभीरात्मा विदिशो व्यादिशो दिशः। अनादिर्भूर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः जननो जनजनमादिर्भीमो भीमपराक्रमः। आधारनिलयो धाता पुष्पहास प्रजागरः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः पणः। प्रमाणं प्राणनिलयः प्राणभृत्प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः। भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः। यज्ञभृत् यज्ञकृत् यज्ञी यज्ञभुक् यज्ञसाधनः यज्ञान्तकृत् यज्ञगुह्य मन्नमन्नादयेव च। आत्मयोनिः स्वयं जातो वैखानः सामगायनः देवकीनन्दनः स्रष्टा क्षितीश पापनाशनः। शङ्खभृन्नन्दकी चक्री सारङ्धन्वा गदाधरः रथाङ्गपाणिरक्षोभ्य सर्वप्रहरणायुधः सर्वप्रहरणायुध। ॐ नमः इति। इदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानामशेषेण प्रकीर्तितं। य इदं शृणुयान्नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमुत्रेह च मानवः। वेदान्तगो ब्राह्मणस्य क्षत्रियो विजयी भवेत् वेश्यो धनसमृद्धः स्यात् शूद्रसुखमवाप्नुयात्। धर्मार्थी प्राप्नुयात् धर्ममर्थार्थीं चार्थमाप्नुयात्। कामानुवाप्नुयात् कामी कामानुवाप्नुयात् कामी प्रजार्थी प्राप्नुयात् प्रजां। भक्तिमान्यः सदुत्थाय शुचिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत्। यशः प्राप्नोति विपुलं ज्ञातिप्राधान्यमेव च अचलां श्रियमाप्नोति श्रेय प्राप्नोत्यमुत्तमम्। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगो द्युतिमान् बलरूपगुणान्वितः रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्तु मुच्येतापन्नापदः। दुर्गान्यतितरत्यासु पुरुषः पुरुषोत्तमः स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः। वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम्। न वासुदेवभक्तानामशुभं विद्यते क्वचित् जन्म मृत्युजरा व्याधि भयं नैवोपजायते। इमं स्तवमधीयानः श्रद्धाभक्तिसमन्वितः युज्येतात्म सुखक्षान्ति श्रीधितिस्मृतिकीर्तिभिः। न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे। द्यौसचन्द्रार्कनक्षत्राखं दिशो भूर्महोदधिः वासुदेवस्य वीर्येण वृजितानि महात्मनः। ससुरासुरगन्धर्वं सयक्षोरगराक्षसं जगद्वशे वर्ततेदं कृष्णस्य सचराचरम्। इन्द्रियाणि मनोबुद्धिः सत्त्वं तेजोबलं धृतिः वासुदेवात्मकान्याहु चित्रं चित्रज्ञ एव च। सर्वागमानमाचारः प्रथमं परिकल्पते आचार प्रभवो धर्मो धर्मस्य प्रभुरच्युतः। ऋषयः पितरो देवा महाभूतानि धातवः जङ्गमाजङ्गमं चेदं जगन्नारायणोद्भवम्। योगो ज्ञानं तथा साङ्ख्यं विद्याशिल्पादिकर्म च वेदशास्त्राणि विज्ञानमेतत् सर्वं जनार्दनात्। एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकशः त्रिलोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुगव्ययः। एवं स्तवं भगवतो विष्णुर्व्यासेन कीर्तितं पठेत् इच्छेत पुरुषः श्रेयः प्राप्तुं सुखानि च। विश्वेश्वरमजं देवं जगतः प्रभवाप्ययं भजन्ति ये पुष्कराक्षं न ते यान्ति प्रभावम् न ते यान्ति पराभवम्। ॐ तत्सदिति श्रीमहाभारते शतसहस्रस्यां संहितायां वैयासिक्यामानुनासिकसनीके पर्वणि भीष्मयुधिष्ठिरसंवादे श्रीविष्णुर्दिव्यसहस्रनामस्तोत्रं सम्पूर्णम्। हरि ओं तत्सत् हरि ओं तत्सत् हरि ओं तत्सत्।